त्वद् वपुः नवकलाय कोमलं प्रेमदोहनम् अशेषमोहनं प्रेमदोहनमशेषमोहनं चिन्मुदात्मकं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहुः अन्वहं स्त्रियः सम्मुमुहुरन्वहं स्त्रिया त्वद्वपुर्नवकलाय कोमलं प्रेमदोहनमशेषमोहनं ब्रह्मतत्त्वपरचिन्मुदात्मकं वीक्ष्य सम्मुमुहु अन्वहं स्त्रिया मन्मथोन्मदितमानसाः मन्मद उन्मदितमानसाः क्रमाद् त्वद्विलोकनरताः ततः त्वद्विलोकनरताः ततः गोपिकाः तव न सेहिरे हरे कानन उपगतिम् अभि अहर्मुगे काननोपगतिमप्यहर्मुगे मन्मथोन्मदितमानसाक्रमात् त्वद्विलोकनरतास्ततस्तदा गोपिकास्तव न सेहिरे हरे काननोपगतिमप्यहर्मुगे निर्गते भवति दत्तदृष्टयः त्वद् गतेन मनसा मृगेक्षणाः वेणुनादम् उपकर्ण्य दूरतः त्वद् विलास कथया अभिरेमिरे त्वद्विलासकथयाभिरेमिरे निर्गते भवति दत्तदृष्टया त्वद्गतेन मनसा मृगेक्षणा वेणुनादमुपकर्ण्य दूरता त्वद्विलासकथयाभिरेमिरे कानन अन्तम् इतवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यय आकलित पादम् आस्थितः व्यत्ययाकलितपादमास्थितः प्रत्यपूरयद वेणुनालिकाम् काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्ययाकलितपादमास्थिता प्रत्यपूरयद वेणुनालिकाम् मारबाण दुद गेचरीकुलं निर्विकार पशुपक्षिमण्डलं द्रावणं च दृशदाम् अभि प्रभो तावगं व्यजनि वेणुकूजिदम् मारबाणदुदगेचरीकुलं निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामभि प्रभो तावगं व्यजनि वेणुकूजिदम्
तत्स्थितं वेणु रन्ध्र तरल अङ्गुलीदलं वेणुरन्ध्र तरलाङ्गुलीदलं ताल सञ्चलित पादपल्लवं तद् स्थितं तव परोक्षम् अभि अहो तत्स्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुः व्रजाङ्कनाः वेणुरन्ध्रतरलाङ्गुलीदलं तालसञ्चलितपादपल्लवम् तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्व्रजाङ्गना निर्विशङ्क भवद् अङ्गदर्शिनीः निर्विशङ्क भवदङ्गदर्शिनी गेचरीः गगमृगान् पशूनपि त्वद् पदप्रणयि काननं च ताः धन्यधन्यम् इति ननु अमानयन् निर्विशङ्क भवदङ्गदर्शिनी गेचरी गगमृगान् पशूनपि त्वत्पदप्रणयि काननं च ता धन्यधन्यमिति नन्वमानयन् आबिभेयम् अधरामृतं कदा वेणुभुक्त रसशेषम् एकदा वेणुभुक्तरसशेषमेकदा दूरतः बदकृतं दुराशया इति आकुला मुहुः इमाः समामुहन् आबिभेयमतरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरधो बदकृतं दुराशये इति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनः इत्थम् अङ्कनाः प्रत्यहं च पुनरित्तमङ्कनाः चित्तयोनि जनिदाद् अनुग्रहाद् बद्धराग विवशाः त्वयि प्रभो नित्यम् आबुः इह कृत्यमूढताम् नित्यमाबुरिह कृत्यमूढताम् प्रत्यहं च पुनरित्तमङ्गना चित्तयोनिजनिदादनुग्रहाद् बद्धरागविवशास्त्वयि प्रभो नित्यमाबुरिह कृत्यमूढताम् रागः तावद् जायते हि स्वभावाद् रागस्तावज्जायते हि स्वभावाद् मोक्षोपायो यत्नतः स्याद् न वा स्यात् तासां तु एकं त्वेकं तद्द्वयं लब्धमासीद् भाग्यं पाहि मां मारुदेश रागस्तावज्जायते हि स्वभावाद् मोक्षोपायो यत्नदा स्यान्न वा स्यात् तासां त्वेकं
तद्वयं लब्धमासीत् भाग्यं भाग्यं पाहि मां मारुदेश।